वंदे वाणी विनायकौ भवानी शंकरौ वंदे श्रद्धा विश्वास रूपिणौ याभ्यां विना न पश्यन्ति सिद्धा स्वान्तस्तमीश्वरम् वंदे बोधमयं नित्यं गुरुं शङ्कररूपिणं यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते सीताराम गुणग्राम पुण्यरण्य विहारिणौ वन्दे विशुद्ध विज्ञानौ अवीश्वर कपीश्वरौ उद्भव स्थित संहार कारिणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं राम वल्लभाम् जन्मायावष्टर्ति विश्वमखिलं ब्रह्मादि देवासुरा यत्तत्त्वादिमृषैः भाति सकलं रज्जौ यथा रमः यत्पादप्लवमेकमेव हि भवाम्भोधे स्थितिविशावतां वन्देऽहं तं शेषकारणं परं रामाख्यमीशं हरिम्। राम अस्तु अद्य महतो सौभाग्यस्य विषयः अस्ति अस्माकं उत्तर प्रदेश संस्कृत संस्थान द्वारा संचालित ऑनलाइन संस्कृत शिक्षण योजना अंतर्गतम प्रेरणा सत्रम प्रचलति। सत्रम यतो हि अद्य अगस्त मासस्य 15 दिनाङ्कः अस्ति, स्वतन्त्रता दिवसः अस्ति। अतः स्वतन्त्रता दिवसमाधृत्य प्रेरणासत्रम् अस्माकं देशस्य स्वातन्त्र्ये संस्कृतस्य संस्कृतज्ञानां च भूमिका इति विषये संस्कृतज्ञानां अत्र हार्दम् अभिनन्दनम्। कस्यचित् कार्यक्रमस्य आरम्भे मङ्गलाचरणं भवति इति अस्माकं परम्परा वर्तते। अतः वैदिक मङ्गलाचरणाय गुरुकुल छात्रान् आह्वयामि। इदानीम् आगत्य वैदिक मङ्गलाचरणं कुर्वन्तु। आर्ष गुरुकुल छात्राः मङ्गलाचरणं कुर्वन्तु। 3 बालकाः। श्रूयते आर्ष गुरुकुल छात्राः? आं महोदय। आं महोदय। सरस्वती वैदिक मंगलाचरण वैदिक भारद्वाजं च पावकानि जीना इभाति यज्ञावाष्टो औहवा या भासो विष्णुष्टसाम यामे विष्णु विचाक्रा प्लवम
आराधना दोनारी माता सस्तिदासी उत्सदाइवो आर्यान्या शांति शोभनम उत्तमम धन्यवाद। इतः परम हर्षिता शुक्लाम आह्वयामि लौकिक मंगलाचरणम कुर्यात्। नमो नमः महोदय। नमो। अद्य अहं सरस्वती वन्दना गायामि। वीणानिनादिनी वन्दनं कुर्मोऽयं देवन्दनं देवन्दनं कुर्मोऽयं देवन्दनं हे पापपुञ्ज विनाशिनी हे भव्य भाव प्रकाशिनी गुरु सत्य शिव सुंदरमयं जगदम्बिके वरदायिनी जगदम्बिके वरदायिनी समबुद्धिदायिनी वन्दनं कुर्मोऽयं वन्दनं देवन्दनं देवन्दनं कुर्मोऽयं वन्दनम् ऐ राष्ट्रशक्ति प्रफुल्लिते अय्यार भावित सेविते स्वरनादमविरल मंजु भावं देवी पूरे भारते देवी पूरे भारते विद्या विधायिनी वन्दनं कुर्मोऽयं वन्दनं देवन्दनं देवन्दनं कुर्मोऽयं वन्दनं। धन्यवादः। अस्तु धन्यवादः हर्षिता शुक्लायै। शोभनम संस्थान गीतिका उत्तर प्रदेश संस्कृत संस्थानम किं करोति किं कार्यमस्ति तद विषयकम संस्थान संबंधी गीतिका अस्ति। तो संस्थान गीतिका गातुम् अहं ट्विंकल आह्वयामि। ट्विंकल आगत्य प्रस्तौतु। नमो नमः सर्वेभ्यो नमो नमः। मम गुरुजनानां नमस्कारः। अद्य अहं संस्थान गीतिकां गातुम् अत्र अस्मि। मम गुरुजनाः कृपया मह्यम् आशीषं ददातु। श्रुति सार भार विचार हारं ग्राहयत् प्रतिपल्मलं निज संस्कृतिं जनमोहिनी संवर्धत कविकुलकलं ऋषिमुनिमहापुरुषादिभूषितं संस्कृतं जनयश्रुतं
संस्थानमें जयतु भुवि उत्तर प्रदेश चमाद्भुतं वसुधादिक विकमनीय रचना सारिकं गुडिमन्दिरं भवभूति पंचमवे भारत भाव भाव चंदिरम कवि कालिदास कला कलापम दर्शयत कवि संश्रितम संस्थानमेत जयतु भुवि उत्तर प्रदेश चमाद्भुतं प्राकृत कवि विकासकं मृदु काव्य विभावकं पुरुषार्थ पद संयोजकं प्रादेशिकं गुरुदर्शकं भाषा प्रसार धैर्यलीनं लौकिकं बुद्धिभावितं संस्थानमेत जयतु भुवि उत्तर प्रदेश चमाद्भुतं प्राकृत का योग प्रयोग पुरोहितादि सुराष्ट्र नेत्राणि मीलित चक्षुषां धृतुमेव विमोचकं साहित्य दर्श मूल वीति नवीन कवि शोधकं संस्थानमेत जयतु भुवि उत्तर प्रदेश चमाद्भुतं संस्थानमेत जयतु भुवि उत्तर प्रदेश चमाद्भुतं। धन्यवादः सर्वेभ्यो धन्यवादः। शोभनम उत्तमम। संस्थान गीतिका सुंदर रूपेण गीत ट्विंकल। अतिथि परिचयार्थम इदानीम् अस्माकं मध्ये अतिथयः उपस्थिताः सन्ति। डॉक्टर वागेवाडी मठ कायकाचार्य शिक्षा शास्त्र। तो अतिथि परिचयार्थम अहम आह्वयामि आस्था शुक्लां। धन्यवादः महोदय। गायन्ति देवा किल गीतकानि धन्यास्तु ते भारत भूमि भागे स्वर्गापवर्गापदमार्गभूते भवन्ति भूयः पुरुषाः सुरत्वात्। नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वया संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां परतया स्वतंत्रता आंदोलने संस्कृतस्य संस्कृत विदुषां च योगदानम् इति विषयम् आधृत्य प्रेरणा सत्रं समाचर्यते। तस्य अंतर्गते आयोजिते सत्रे अस्मिन् अस्माकं महता सौभाग्येन मुख्यवक्तृरूपेण संस्कृत समाराधकाः श्रीमन्तः डॉक्टर कुमारः बागेवाडी मठः महोदयाः समागताः सन्ति। एते महाभागाः तिरुपतिस्थस्य राष्ट्रीय संस्कृत विश्वविद्यालयस्य शिक्षाशास्त्र विभागस्य सहायकाचार्याः वर्तन्ते। एते महोदयाः देहलीस्थस्य संस्कृत संवर्धन प्रतिष्ठानस्य शृङ्गेरी कार्यालये वर्षद्वयं, बेङ्गलुरु कार्यालये वर्षत्रयं च वेदान्तस्य भाषा संस्कृतं पठ्यताम्, आयुर्वेदस्य भाषा संस्कृतं पठ्यताम्, योगस्य भाषा संस्कृतं पठ्यतां च इति तिसृषु पुस्तक निर्माणस्य दृश्योपकरण निर्माणस्य च परियोजनासु वरिष्ठ संशोधक रूपेण कार्यं कृतवन्तः। अथ च
शताधिक संभाषण शिबिराणि अपि चालितवन्तः। एते महाभागाः सम्प्रति संस्कृतभारती आन्ध्रप्रदेशस्य प्रान्तशिक्षणप्रमुखाः अपि सन्ति। एतादृशानां महोदयानां पाथेयं वयम् अद्य प्राप्स्यामः। अस्य सत्रस्य प्रेरणादायकाः वर्तन्ते अस्माकं संरक्षकाः निदेशक महोदयाः श्रीमन्तः विनय श्रीवास्तव वर्याः। अस्माकं योजनायाः प्रभारी रूपेण वर्तन्ते प्रधान सहायकाः श्रीमन्तः भगवान सिंह चौहान वर्याः। येषां नेतृत्वे समग्रमपि प्रशिक्षणं सम्पद्यते। ते सन्ति अस्माकं प्रशिक्षण प्रमुखाः श्रीमन्तः सुधिष्ठकुमार मिश्र महोदयाः। योजना समन्वयने, कक्षा प्रबन्धने, प्रशिक्षक प्रबन्धने च ये अहर्निशम् अस्माकं मार्गप्रशस्तं कुर्वन्ति तेषु समन्वयकेषु आचार्याः धीरज मैथाणी महोदयाः, श्रीमन्तः दिव्यरंजन महोदयाः, सुश्रियः राधा शर्मा महोदयाः च सन्ति। कार्यालये भूत्वा ये अस्माकं सहायतां कुर्वन्ति तेषु शान्तनु मिश्र महोदयः, शिवम शुक्ल महोदयः, पूनम महोदया च सन्ति। अन्तिमे एतस्मिन् सत्रे येषां प्रशिक्षकाणां सहभागिता वर्तते तेषु रजनीश कुमार महोदयः, पूजा वाजपेयी महोदया, सत्यप्रकाश मिश्र महोदयः, दिवाकर मणि त्रिपाठी महोदयः, शशिकांत महोदया च सन्ति। अस्तु, नमो नमः। जयतु संस्कृतं, जयतु भारतं। धन्यवादः। आस्था शुक्ला महोदय सम्यक् परिचयं कारितवती। तस्यै धन्यवादः। स्वागतगीताय हर्षित पंतम् आह्वयामि। अत्र स्वागतगीतं प्रस्तौति। हर्षित पंत। जी गुरुजी, नमो नमः। सुनाए गुरुजी? प्रणति भावैर्व्याहरामः स्वागतं शुभवन्दनं। प्रणति भावैर्व्याहरामः स्वागतं शुभवन्दनं। शब्दपुष्पैराचरामः स्वागतम् अभिवन्दनं। शब्दपुष्पैराचरामः श्रीमतामभिनन्दनम्। भवन्तो निरताः सदा सुरभारती समुपासने। अमृतकामा रताः वाङ्गय पयः सागरमन्थने। दर्शनं भवतां किमपि पुण्योदयस्य निदर्शनम्। प्रणति भावैर्व्याहरामः स्वागतम् अभिवन्दनम्। अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय प्रीतिकुमकुम अक्षते भावै समन् तस्मिन् निधाय नयन दीपै वयं कुर्मो मतिमतां निरार्जनम्। प्रणति भावैर्व्याहरामः
स्वागतं शुभवन्दनं यथा ज्योतिषमति जाता निशा शशिना शोभते भवद्भिर्विहिता तथा धन्या सभेयं मोदते उपकृता कुरुते सतां भवतां हि गुणगणा कीर्तनं प्रणति भावैर्व्याहराम स्वागतम् अभिनन्दनम् शब्दपुष्पैराचरामः स्वागतं शुभवन्दनम् श्रीमतामभिनन्दनम् स्वागतं शुभवन्दनम्। धन्यवादः। उत्तमम् उत्तमम्। स्वागतगीताय हर्षित पंथाय धन्यवादः। अस्माकं मध्ये समन्वय गणेभ्यः माननीय दिव्यरंजन महोदय उपस्थिताः सन्ति। अतिथीनां वाचिक स्वागतं संस्थानस्य वृत्तकथनार्थं च महोदयान् अहम् आह्वयामि। महोदयाः अत्र आगत्य स्वागतं कुर्युः। वन्दे संस्कृतमातरम्। महोदयं हर्षस्य विषयः यत् अद्य स्वतन्त्रता दिवस समारोहे स्वतन्त्रता दिवसे स्वतन्त्रता आन्दोलने संस्कृतस्य संस्कृतविदुषां च योगदानम् इति विषयम् आधृत्य उत्तरप्रदेश संस्कृत संस्थान माध्यमेन प्रेरणसत्रम् एतत् समायोज्यते। तत्र अद्यतनसत्रे ये प्रेरकाः वर्तन्ते येषाम् अमूल्यं पाथेयं मार्गदर्शनम् अनुभवान् च वयमद्य श्रोष्यामः। ते सन्ति डॉक्टर कुमार वागेवाडी मठवर्याः। सर्वादौ अहम् एतेषां महोदयानाम् उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। अस्माकं संस्थानस्य मान्याः निदेशकाः येषां मार्गदर्शनं येषां सान्निध्यं वयं सदैव प्राप्नुमः तेषाम् अथ च समेषामपि मान्यानां संस्थानस्य अधिकारिणां प्रशिक्षण प्रमुखाणां प्रशिक्षण समन्वयकानां अथ च अहर्निशं संस्कृतस्य प्रचाराय प्रसाराय च सततं प्रयत्नमानानाम् अस्माकं समेषामपि प्रशिक्षकाणाम् अथ च यान् विना एतादृशानि सत्राणि कदाचित् न सम्भवेयुः तादृशाणां समेषामपि सरस्वती साधन तत्पराणां प्रशिक्षुणाम् अहम् उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। यद्यपि भवन्तः समेपि संस्थानेन सह परिचिताः पुनरपि संस्थानस्य किञ्चित् वृत्तं कार्याणि अत्र भवतां पुरस्तात् अहं वच्मि। संस्थानस्य यदा स्थापना अभवत् नाम्ना एव ज्ञायते कश्चन भाषा विभागः उत्तर प्रदेश सर्वकारस्य यस्य स्थापना समय लक्ष्यम् एतदेव आसीत् संस्कृत भाषायाः प्रचार प्रसारः। एतल्लक्ष्यं पूरयितुं साधयितुं च अस्य लक्ष्यस्य प्राप्ते
सर्वाणि कार्याणि संस्थानमाध्यमेन प्रचलन्ति। तेषु कार्येषु अन्यतमाः सन्ति एतादृशी योजनाः। योजनासु अन्यतमा वर्तते अस्माकं ऑनलाइन माध्यमेन संस्कृत भाषा शिक्षण योजना। प्रायः प्रतिमासं 30तः 40 कक्षाः ऑनलाइन माध्यमेन प्रातः 8 आरभ्य रात्रौ 9 पर्यन्तं प्रचलन्ति। एतासु कक्षासु न केवलं भारतात् विदेशेभ्यः अपि छात्राः पठन्तः सन्ति। अयं प्रकल्पः एतदर्थमेव प्रचालितः यत् बहवः सन्ति ये संस्कृतं पठितुम् इच्छन्ति, परं स्थानाभावात् समयाभावात् तत्र न पठितुं पारयन्ति। परम् अनया योजनया स्वसमयानुगुणं स्वस्थाने एव स्थित्वा स्वसौविध्यानुगुणम् ऑनलाइन माध्यमेन छात्राः संस्कृतं पठित्वा लाभान्विताः भवन्ति। यथा अस्मिन् मासे एव प्रायः 36 कक्षाः प्रचलन्ति। प्रायः 2000 यावन्तः छात्राः अस्मिन् मासे अपि सर्वासु कक्षासु आहत्य पठन्तः सन्ति। तथैव एका योजना प्रचलति, प्रदेशव्यापिनी योजना वर्तते गृहे गृहे संस्कृतम् इति। गृहे गृहे संस्कृतम् अस्याः योजनायाः लक्ष्यं किं नाम्ना एव ज्ञायते। प्रतिगृहं संस्कृतं भवेत्, अर्थात् अस्माकं समेषामपि भारतीयानां व्यवहारिकी भाषा संस्कृतं भवतु इति धिया एषा योजना। प्राय उत्तर प्रदेशे सर्वेष्वपि जनपदेषु इयं योजना प्रतिमासं प्रचलति। तथैव अस्माकं संस्कृते निहितविद्याः सुरक्षिताः स्युः। संस्कृते अन्येऽपि अवसराः आगच्छेयुः, प्राप्नुयुः छात्राः। एतदर्थम् ऑफलाइन माध्यमेन एव योगकक्षाः, पौरोहित्यकक्षाः, ज्योतिष कर्मकाण्डादि कक्षाः प्रचलन्ति। तथैव ये संस्कृत विषयं स्वीकृत्य यूपीएससी परीक्षां लिखितुम् इच्छन्ति तेषां कृते अपि कक्षायाः व्यवस्था वर्तते। तत्र वैशिष्ट्यम् एतत् एताः सर्वाः अपि कक्षाः प्रायः प्रतिदिनं यथा ऑनलाइन माध्यमेन 40 कक्षाः प्रचलन्ति, ऑफलाइन माध्यमेन प्राय 50 यावन्तः कक्षाः प्रचलन्ति। तत्र योग कक्षाः 40, पौरोहित्य कक्षाः 35 यावन्तः, ज्योतिष कक्षा तथैव बह्व्यः कक्षाः प्रचलन्ति। प्रायः संस्थानमाध्यमेन यदि अहम् आहत्य पश्यामिश्चेत् प्रायः 8,000-10,000 यावन्तः छात्राः प्रतिमासं पठन्तः सन्ति। विशिष्टता का एतासां कक्षाणां सर्वाः अपि कक्षाः व सर्वे अपि छात्राः निःशुल्कत्वेन अत्र पठन्तः सन्ति। तथैव छात्राणाम् उत्साहवर्धनाय छात्राणां कृते प्रतियोगितानाम् आयोजनम्, अस्माकं ये विद्वांसः सन्ति तेषां कृते सम्माननकार्यक्रमः, पुस्तकानां पत्रपत्रिकाणां च प्रकाशनं, संस्कृतसम्मेलनानि, शोधसङ्गोष्ठयः, व्याख्यानमालाः एतादृशाः बहवः कार्यक्रमाः आवर्षं संस्थानमाध्यमेन प्रचलन्ति। तत्र अहं मन्ये भवन्तः समेपि सहायकाः एव। यदि भवन्तः सहायकाः न स्युः चेत् कदाचित् एताः सर्वाः अपि योजनाः निष्फलाः भवेयुः। अतः पुनरेकवारं भवतां समेषामपि स्वागतं कुर्वन् भवद्भ्यः सर्वेभ्यः शुभकामनाः प्रयच्छन्, अथ च भवन्तः अनेन प्रकारेण एव सहायकाः भवन्तु, येन अस्माकं सर्वेषां यत् लक्ष्यमस्ति संस्कृतभाषा अस्माकं व्यवहारिकी भाषा भवतु,
यत् लक्ष्यम् अस्य लक्ष्यस्य पूर्तिः भवेत्। यथा भवन्तः अत्र पठन्ति तथैव अन्यान् अपि प्रेरयन्तु। स्वमित्राणि, स्वबान्धवान् सर्वान् अपि परिचितान् प्रेरयन्तु। अनया योजनया ते समेऽपि लाभान्विताः भवेयुः। पञ्जीकरणं कृत्वा अत्र कक्षामपि पठेयुः। एतावत् एव विनिवेद्य स्वां गिरां विरमामि। धन्यवादः। महोदयेभ्यः बहुशः धन्यवादाः। अनुभवकथनार्थं रश्मि महोदयाम् आह्वयामि। रश्मि महोदय। सर्वेभ्यः नमो नमः। अद्य सर्वे सदस्याः स्वतन्त्रता दिवसस्य हार्दिकाः शुभकामनाः। मम नाम रश्मि अस्ति। अहम् उत्तर प्रदेश राज्यस्य नोएडा नगरे वसामि। अहं गृहिणी अस्मि। अहम् 8 रात्रि संस्कृत कक्षायां पठामि। मम महोदया पूजा महोदया अस्ति। सा कक्षायां पाठं सरला भाषां पाठयति। सा कक्षायाम् अहं प्रतिदिनम् उपस्थितुम् इच्छामि। भवत्याः पाठ्यं संस्कृत मनोरञ्जकं भवति। धन्यवाद। बहु उत्तमं। रश्मि स्व अनुभव कथनम् उक्तवती। धन्यवादाः रश्मि महोदय। धन्यवाद महोदय। गीत संस्कृत गीताय लक्ष्मी वंदे सदा स्वदेशम समसामयिक गीतम प्रस्तौत। सर्वेभ्यो नमो नमः। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम भारतीयत्र सन्ततिः। वन्दे सदा स्वदेशम् एतादृशं स्वदेशं गंगा पुनाति भालं रेवाकटि प्रदेशं वन्दे सदा स्वदेशम्। काशी प्रयाग मथुरा वृन्दाटवी विशाला द्वारावती सुकांची विदिशादितीर्थमाला सम्भूषयन्ति कामं यस्य प्रशान्त वेशं गंगा पुनाति भालं रेवाकटि प्रदेशं वन्दे सदा स्वदेशम्। सलिलं सुधा मधुरितं पवनोऽपि गन्धवाही चरितं विकल्पकलितं धर्मोदयावगाही यत्प्राङ्गणं शबलितं कौतूहलैर्शेषं गंगा पुनाति भालं रेवाकटि प्रदेशं वन्दे सदा स्वदेशम्। गायन्ति यस्य देवा शुभगीतकानि नित्यं सर्वे भवन्तु सुखिनो यस्यैतदेव कृत्यम्। अभयप्रदोपदेशा शमयन्ति पापलेशं गंगा पुनाति भालं रेवाकटि प्रदेशं वन्दे सदा स्वदेशम्। एतादृशं स्वदेशं गंगा पुनाति भालं रेवाकटि प्रदेशं
आद्यापियार्थ नीति विस्मापयात् यनल्पम् उतोष्य विश्व शान्तिं भावञ्च मित्रकल्पम् वन्दे ध्वजं त्रिवर्णं वन्दे गृहीतकेशं गङ्गा पुनातिभालं रेवाकटिप्रदेशं वन्दे सदा स्वदेशम् एतादृशं स्वदेशं गङ्गा पुनातिभालं रेवाकटिप्रदेशं वन्दे सुलोकतन्त्रं वन्दे सशक्तदेशं वन्दे स्वतन्त्रदेशं वन्दे विशालदेशं वन्दे स्वतन्त्रदेशं वन्दे विशालदेशं। धन्यवादः। धन्यवादः लक्ष्मी महोदयायै। इदानीं सः समयः आगतः यस्य वयं प्रतीक्षारताः स्म। अस्माकं मध्ये मुख्य अतिथि महोदयाः उपस्थिताः सन्ति। मुख्य अतिथि महोदयान् अहं प्रार्थयामि। डॉक्टर कुमार वागेवाडीमठ महोदयां प्रार्थयामि अत्र स्व मधुर वचोभिः प्रेरणाभिः अस्मान् सिञ्चन्। सर्वेभ्यः नमो नमः। मम ध्वनिः श्रूयते? आं महोदय। स्पष्टतया। शारदा शारदाम्बोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। अद्य उत्तरप्रदेश संस्कृत संस्थानं लखनऊ द्वारा इयं कक्ष्या सञ्चाल्यते। तत्र तावत् विशेषरूपेण स्वातन्त्र्यदिनस्य सर्वेषां कृते आदौ हार्दानि अभिनन्दनानि शुभाशयान् च अहं सूचयामि। अत्र कक्षायाः आयोजकाः एकेचन वरिष्ठाः अत्र सन्ति। तेभ्यः सर्वेभ्योऽपि नमोवाकं समर्पयामि। एवमेव अत्र कार्यक्रमसञ्चालकेभ्यः तथैव स्वागतं ये कृतवन्तः तेभ्यः, अन्ये च ये वेदघोषादिकं कृतवन्तः, गीतानि च श्रावितवन्तः, अनुभवकथाः च उक्तवन्तः, तेभ्यः सर्वेभ्यः नमोवाकम्। अद्य वयं सम्मिलिताः स्मः स्वतन्त्रसङ्ग्रामे संस्कृतस्य तथैव संस्कृतविदुषां योगदानं कीदृशम् आसीत् इति किञ्चिदेव ज्ञातुम्। अत्र विद्यमानेषु अनेके जनाः मत्तः ज्येष्ठाः सन्ति, बहून् विषयान् जानन्ति। तथापि यथामति अहं कतिचन विषयान् भवतां पुरस्तात् वदिष्यामि। वयं जानीमः यत् एतद् देशप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः इति। पश्यन्तु, एतादृश वाक्यानि यानि सन्ति, श्लोकाः ये सन्ति, तैः अनेके जनाः प्रेरिताः नित्यं जीवने
तेषां चारित्र्य रक्षणं चेत् तेषां वीरतां शूरतां च प्रदर्शयन्ति। पश्यन्तु, इयं या धरिणी अस्ति, भूमि अस्ति, एतां भूमिं भारतीयाः कदापि जड वस्तु रूपेण न दृष्टवन्तः, अपितु एतां भूमिं भारत माता इति मातृरूपेण दृष्टवन्तः सन्ति। अतएव देशभक्ताः सन्ति अस्माकं भारतीयाः, न तु देशप्रेमिणः। देशप्रेमिणः इत्युक्ते प्रेम्णः किञ्चित् स्थानं न्यूनं भवति, भक्त इत्यस्य स्थानम् अत्यधिकं भवति। अतएव भारत मातरं वयं साक्षात् भूमिरूपेण न, अपितु मातृरूपेण वयं हृदये स्थापितवन्तः स्मः। अतएव वयं नित्यं प्रातःकाले वदामः, समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे इति। पश्यन्तु, एतादृश श्लोकाः सन्ति एते। समुद्रवसने देवी, हे भारतमातः, भवत्याः वसनं नाम वस्त्राणि यानि सन्ति, तानि वस्त्राणि कानि सन्ति इति चेत् समुद्राः एव भवत्याः वस्त्राणि सन्ति। पर्वतस्तनमण्डले सह्य, हिमालय, विन्ध्य इत्यादयः ये पर्वताः सन्ति ते एव स्तनमण्डलानि सन्ति। साक्षात् त्वं का अस्ति भारतमाता इति चेत् विष्णुपत्नी अस्ति। यः रक्षकः अस्माकं विष्णुः, तस्य पत्नी भवति। तादृशीम् अहं, तादृश्याः भारतमातुः पादस्पर्शः भवति, अतः क्षमस्व माम् इति प्रार्थनां कृत्वा वयं तस्याः उपरि पादस्थापनं कुर्मः। एतादृश संस्कारवन्तः वयं भारतीयाः स्मः। एतादृश संस्कारः नित्यं यदा वेदकालः आसीत् तदारभ्य अधुनातनपर्यन्तं नित्यं गंगारूपेण प्रवहति एषः संस्कारः इति वक्तुं शक्यते। पश्यन्तु, वयं सर्वेपि जानीमः एव, भारतस्य प्रतिष्ठे द्वे इति, संस्कृतं संस्कृतिः इति च। यदा आङ्ग्लेयाः मुख्य विषयं प्रति अहम् आगच्छामि, किमर्थम् एतत् वदामि इत्युक्ते, यदा आङ्ग्लेयाः अथवा अनेके जनाः भारत भूमौ अत्र भारतीयाणाम् उपरि आक्रमणं कृतवन्तः, भारत भूमेः उपरि आक्रमणं कृतवन्तः, तदा बहवः जनाः सहस्रवर्षेभ्यः आक्रमणानि प्रचलन्ति भारतस्य उपरि। परं भारतस्य शौर्यं वीर्यं कथमस्ति इति चेत् सर्वमपि संस्कृत आधारितमस्ति, संस्कृति आधारितमस्ति। अतएव भारतीयाः शूराः वीराः भारत मातरम् एतावत्पर्यन्तं रक्षितवन्तः। भारत भूमेः रक्षणार्थं स्थितवन्तः। वेदेषु उच्यते, माता भूमिः पुत्रोऽहं पृथिव्याः इति। एतादृशीं भावनां मनसि निधाय राष्ट्रभक्ताः स्वातन्त्र्यार्थं नित्यम् अहर्निशं ते युद्धं कृतवन्तः। शान्तिद्वारापि, केचन सत्याग्रह इत्यादि द्वारापि भारतं स्वातन्त्र्यं कृतवन्तः। केचन जनाः तत्रापि कार्यं वा साधयेयं, देहं वा पातयेयम् इति अत्यन्तं कठोररूपेण क्रान्तिकारिणः अपि अभूवन् भारतदेशे। ते अपि
संस्कृतज्ञाः आसन् इति वक्तुं महतः आनन्दस्य विषयः भवति एषः। यतः चंद्रशेखर आजाद यस्य नाम श्रवणमात्रेणैव यस्मिन् राष्ट्रे सूर्यः अस्तं न गच्छति तादृश राष्ट्रस्यापि हृदये कंपः जायते स्म। तादृशः चंद्रशेखर आजाद सोपि संस्कृत छात्रः आसीत्। सः मध्यमां पठित्वा अनन्तरम् अग्रे विद्यार्जनं कर्तुं न शक्तवान्। कारणं भारतमातुः आह्वानम् आसीत्। भारतराष्ट्रं सः आङ्ग्लेयानां हस्ततः उन्मोचयितुम् इष्टवान्। तदर्थं सः संस्कृत पठनं मध्ये त्यक्त्वा सः राष्ट्रकार्याय आगतवान्। तादृशः देशभक्तः चंद्रशेखर आजाद अपि राष्ट्रभक्तः, संस्कृत छात्रः, संस्कृत विद्वान्। तस्य कुले केचन आसन्, तेपि संस्कृत विद्वांसः आसन् इति वयं वक्तुं गर्वम् अनुभवामः। तस्य चंद्रशेखर आजाद महोदयस्य मातुः मनीषा आसीत्, इच्छा आसीत् मम पुत्रः संस्कृत विद्वान् भवेत् इति। परं राष्ट्रं चिन्तयति स्म। एतादृश पुत्रः अपेक्षितः अस्ति। संस्कृत पुत्रः राष्ट्रकार्यं कुर्यात्, क्रान्तिकार्यं कुर्यात् इति। तदर्थं चंद्रशेखर आजादः राष्ट्रकार्याय 15 वयसि एव सः आगतवान्। एतादृश अनेके जनाः सन्ति। एवं बालगंगाधर तिलक महोदयं यदि वयं पश्यामः, बालगंगाधर तिलक महोदयस्य ज्योतिष शास्त्रे अत्यन्तं प्रवीणः सः बालगंगाधर तिलक महोदयः। स एव वेदानां कालं सर्वमपि स्वस्य ग्रन्थेषु स्वविषयेषु च स प्रतिपादितवान् अस्ति। वेदानां कालादिकं तादृश ज्योतिर्विद्वान् आसीत् एषः बालगंगाधर तिलक महोदयः। पश्यन्तु, यावन्ति वर्षाणि अत्र आङ्ग्लेयाः भारतस्य उपरि आक्रमणं कृत्वा अत्र ते अधिकारं स्थापितवन्तः, तथापि ते न ज्ञातवन्तः भारतीयानां मनोभावं, भारतीयानां शूरत्वं, भारतीयानाम् उपरि जयं कथं वयं साधयेम इति चिन्ताकुलाः आसन्। तदर्थमेव मेकाले इति महोदयं प्रेषितवन्तः। स च मेकाले समग्र भारतम् अटितवान्। समग्र भारतम् अटित्वा दृष्टवान् किं चलति भारते। एतादृश अत्यन्तं सदृढाः एते कथं सन्ति इत्यादि यदा परिशीलितवान्, तस्य फलरूपेण सः लिखति, भारतेषु यावत् पर्यन्तं गुरुकुल शिक्षणम् अस्ति, भारते यावत् पर्यन्तं संस्कृत अध्ययनं चलति, संस्कृतिः अस्ति, तावत् पर्यन्तं भारतीयानाम् उपरि जयं साधयितुं न शक्यते इति मेकाले महोदयः पत्रं लिखति। पश्यन्तु, अस्माकं गुरुकुल पद्धतिः कथमासीत्। गुरुकुलम् इत्युक्ते गुरुकुले एकेपि यत्किमपि अध्ययनं कर्तुं शक्नुवन्ति स्म। 64 कलानाम् अध्ययनम् अध्यापनं च भवति स्म। यः यथा इच्छति, छात्रं यथा छात्रानुगुणं शिक्षणमासीत्। तादृश शिक्षण व्यवस्था गुरुकुलेषु आसीत्। युद्धतन्त्रं पाठयन्ति स्म, गूढाचार शिक्षणं पाठयन्ति स्म, आर्थिक व्यवस्थां पाठयन्ति स्म, राजनीतिं पाठयन्ति स्म। एतादृश गुरुकुल शिक्षणम् अस्माकं भारतदेशे आसीत्। अत एव सः चिन्तितवान्, अत्र पठित्वा आगच्छन्ति एते राष्ट्रभक्ताः, एतेषां विरोधं कर्तुं न शक्नुमः वयम्। अतः गुरुकुल पद्धतिं नाशयामः प्रथमं,
भारतीय शिक्षां नाशयामः इति मेकाले महोदय किं कृतवान् भारतस्य नाशनम् अथवा भारतीयानां नाशः भवेत् इति चेत् भारतीयाः दासाः भवेयुः इति चेत् अस्माभिः किं कर्तव्यम् इति पृष्टे सति सः वदति भारतीय शिक्षा पद्धतिं नाशयामः तथैव भारतीय संस्कृतिं नाशयामः इति। पश्यन्तु यावत् पर्यन्तं भारतीय शिक्षा प्रणाली आसीत् यावत् पर्यन्तं जनेषु संस्कृतिः आसीत् तावत् पर्यन्तं भारतीयानाम् उपरि आक्रमणं भवति चेदपि भारतीयत्वं तथैव स्थिरम् आसीत्। अतएव सः सर्वं विलोक्य रिसर्च कृत्वा सः एतस्य नाशः भवति चेत् भारतीयाः नष्टाः भवन्ति इति सः तदर्थं प्रयत्नं कृतवान्। अतः सहस्रवर्षेभ्यः मोगलाः म्लेच्छाः बहवः जनाः आक्रमणं कृतवन्तः भारतस्य उपरि, परं भारतं कदापि एवं बलेन जेतुं न शक्यते इति मेकाले जानाति स्म। अतः मेकाले किं कृतवान् भारतीयाः जेतव्याः इति चेत् तेषां शिक्षणपद्धतिं नाशयतु इति ब्रिटिश जनानां कृते आदेशं दत्तवान्। तदा ये गुरुकुलेषु संस्कृतादिकं पठन्ति स्म संस्कृतम् अत्यन्तं दूरे स्थापितवन्तः। आंग्लं पठेयुः इतर भाषां पठेयुः संस्कृतात् दूरे कृतवन्तः। तेन राष्ट्रीय भावना नष्टा। तदा यदा यदा राष्ट्र भावना नश्यति राष्ट्रीयता नश्यति संस्कृतिः नश्यति तदा स्वयमेव दासाः भवन्ति। तादृश कार्यं सः कृतवान्। तेन कारणेन बहुषु जनेषु वीरता शूरता यत्किमपि आसीत् तत्सर्वं विनष्टं जातं। तेन कारणेन बहवः जनाः शान्तिप्रियाः अभवन्। शान्त्या कदापि वयं भारतीयाः शान्तिप्रियाः स्मः। केषां कृते शान्तिप्रियाः? ये च अत्र आश्रयम् अन्विष्य आगच्छन्ति तेभ्यः भारतीयाः शान्तिप्रियाः सन्ति। ये च आक्रमणं कर्तुं तेषां बलं प्रदर्शयितुम् आगच्छन्ति तेषां कृते कदापि भारतीयाः शान्तिप्रियाः नासन्। तेषां कृते यथोत्तरं दत्तवन्तः। एवं अनेके विद्वांसः बहुविध कार्याणि कृतवन्तः। तत्र कतिचन विषयान् वदामि अहं। पश्यन्तु, यदा संस्कृतस्य नाशनं कृतवन्तः तदा बहवः संस्कृतपण्डिताः चिन्ताग्रस्ताः अभवन्। तदर्थं कश्चन जयगोपाल तर्कालङ्कार इति महोदयः विलियम्स् कृते पत्रं लिखति। संस्कृतेन एव श्लोकमाध्यमेन पत्रं लिखति। सः किं लिखति पश्यन्तु। अस्मिन् संस्कृत पाठ सद्य सरसि वस्थापिता ये सुधिः हंसा कालवशेन पर पक्षरहिताः दूरं गते ते त्वयि तत्तीरे निवसन्ति सम्प्रति पुनर्व्याधा तदुक्षिप्तये तेभ्यस्त्वं यदि पासि पालयक तदा कीर्तिश्चिरं स्थास्यते इति। पश्यन्तु, विलियम्स् कृते सः लिखति, अयि भो भवान् पालकः अस्ति, संस्कृतं न नाशयतु। संस्कृत पंडिताः अत्र जीवन्ति, संस्कृतस्य उपरि आघातं न करोतु इत्यादि बहुधा लिखति। तस्य उत्तररूपेण विलियम्स् अपि संस्कृतेन एव उत्तरं ददाति। विधाता विश्वनिर्माता हंसस्तत् प्रियवाहनः अतः प्रियतरत्वेन रक्षति स एव तान् इति। एवं रूपेण यः विधाता अस्ति सः रक्षति संस्कृतज्ञानतः चिन्तां न करोतु इति। एते आक्रमणं कृत्वा संस्कृतनाशनं कर्तुं यतमानाः आसन्,
पुनश्च ते वदन्ति विधाता रक्षति संस्कृत जनान् इति। एवं रूपेण ते अत्यन्तं सुचारुरूपेण वञ्चनं कृतवन्तः। संस्कृत पत्रिकाः आसन् तस्मिन् काले, यत्र एतेषां कुतन्त्र विषये पत्रिकासु बहुधा लिख्यते स्म, यथा संस्कृत चंद्रिका, सूनृतवादिनी, ज्योतिष्मती इत्याद्याः तिस्रः विशेषरूपेण पत्रिकाः आसन्। ताः पत्रिकाः आङ्ग्लेयानां दुष्कृत्यं सर्वमपि अत्यन्तं सुचारुरूपेण वर्णयन्ति स्म। ताः पत्रिकाः पठित्वा क्रान्तिकारिणः अत्यन्तं खिन्नाः सन्तः। ते किमपि करणीयम् इति तेषु देशभक्तिः जागर्ति स्म। न केवलं पत्रिकाः, संस्कृतजनाः वीथिनाटकमाध्यमेन जनेषु राष्ट्रभक्तिं जागरयन्ति स्म। एवं संस्कृतगीतमाध्यमेन, श्लोकमाध्यमेन, कथामाध्यमेन, गूढचारसन्देशमाध्यमेन संस्कृतस्य प्रयोजनं कृतवन्तः। यतः अनेके आङ्ग्लेयाः संस्कृतं न जानन्ति स्म इत्यतः गूढचारभाषात्वेनापि संस्कृतस्य प्रयोगं कृतवन्तः स्वतन्त्र आन्दोलन सन्दर्भे। एवं इंडियन नेशनल कांग्रेस यद् स्थापितमासीत् 1885 तमे वर्षे, तदपि गोकुलदास तेजपाल संस्कृत कॉलेज मध्ये, मुंबई नगर्यां विद्यमाने गोकुलदास तेजपाल संस्कृत कॉलेज मध्ये ह्यूम महोदय द्वारा इंडियन नेशनल कांग्रेस स्थापनां कृतवन्तः। तद्वारा आङ्ग्लेयानां विरोधः करणीयः, कथं भारतमातुः विमोचनं करणीयम् इत्यादि बहुधा चिन्तितवन्तः। एवं अनेके विषयाः सन्ति। तत्र विशेषरूपेण वक्तव्यं चेत् राष्ट्रजागरणाय देशभक्तेषु अत्यन्तम् उत्साहदानाय च विशिष्टम् एकं गीतमस्ति, तदेव वन्दे मातरम् इति। वन्दे मातरं गीतं कीदृशं गीतमस्ति पश्यन्तु। तद् गीतं केवलं कर्णश्रवणाय रचितं गीतं नास्ति, एवमेव आनन्दाय गानार्थं गीतं नास्ति, राष्ट्रभक्तिजागरणार्थं विद्यमानं गीतं तद् वन्दे मातरं। तद् गीतश्रवणानन्तरं, तद् गीतगानानन्तरं जनेषु सर्वेषु अपि राष्ट्रभक्ति तथा जागृता अभवत्। तेन अत्यन्तं प्रेरिताः अनेके राष्ट्रभक्ताः क्रान्तिकारिणः भूत्वा ते राष्ट्ररक्षणार्थं सर्वेपि एकक्षणमेव आगतवन्तः। पश्यन्तु तत्र विद्यमान पंक्तयः कथं सन्ति। त्वं हि दुर्गा दशप्रहरणधारिणी इति एतादृश गीतं वयमिदानीं न गायामः। अत्यन्तं दुःखस्य विषयः। कदापि वयं शान्तिम् इच्छामः, कदा शान्तिम् इच्छामः, यदा तादृश प्रसङ्गः अस्ति, अस्माकं पुरतः विद्यमानाः शान्तिप्रियाः सन्ति चेत् वयमपि शान्तिम् इच्छामः। अस्माकं पुरतः विद्यमानाः यदि अत्यन्तं दौर्त्यम् आचरन्ति, हिंसा कुर्वन्ति, तर्हि अस्माभिरपि तादृशम् उत्तरं देयं भवति, अन्यथा वयं नपुंसकाः भवामः। अत एव भारतमाता कथम् आसीत् इति चेत्, भारतमाता रक्षणधात्री अस्ति, तथैव दुर्गा अपि अस्ति, यस्याः हस्ते त्रिशूलः अस्ति। तादृश दुर्गा अपि, दुर्गा स्वरूपिणी अपि अस्ति। तदेव महर्षि अरविन्दः, यः सन्तः अस्ति, महर्षि अस्ति, अस्माकं कालीनः महर्षि, सः स्वप्नावस्थायां भारतमातुः स्थितिं पश्यति। यदा सः निद्रायाम् आसीत् तदा स्वप्नावस्थायां भारतमातुः दर्शनं भवति। सा कीदृशी स्वरूपिणी आसीत् इत्युक्ते काली स्वरूपिणी आसीत् इति तत्र वर्णनं करोति। भारतमातुः अत्यन्तं
भवानी भारती इति नामक काव्ये भारतमातुः वर्णनं करोति। भारतमाता स्वस्य करालरूपं दर्शितवती, अतः युद्धार्थं सिद्धाः भवन्तु पुत्राः इत्यादि सोऽपि महर्षि लिखति। एवं अनेके जनाः अत्र प्राणान् त्यक्तवन्तः। तत्रापि केषाञ्चन नामानि अहम् अत्र वक्तुम् इच्छामि। पंडित क्षमाराव महोदयः सत्याग्रह गीता इत्येव रचितवान् अस्ति महोदयः, यत्र विशेषरूपेण आङ्ग्लेयानां दुष्कृत्यानि, अत्याचाराणि, क्रौर्यं सर्वमपि वर्णितवान् अस्ति। एवमेव वर्णाश्रम विषये यत्र अफ्रीका देशे महात्मा गांधी महोदयेन यत्किमपि कार्यं कृतं तद्विषये वर्णितवान् अस्ति। तथैव सैमन्स् आयोग विषये वर्णितवान् अस्ति। अनन्तरं इर्विन् महोदयस्य सन्देश विषये वर्णितवान्। तस्य प्रत्युत्तर रूपेण महात्मा गान्धिना किं लिखितम् इत्यादि अपि तत्र वर्णितवान् अस्ति। एवमेव किं वदामः, लवणस्य सत्याग्रहः यद् भवति गुर्जरदेशे, तस्यापि दण्डी सत्याग्रह विषयेपि अत्यन्तं सुचारुरूपेण संस्कृते वर्णितवान् अस्ति महोदयः। एतादृशाः अनेके वीराः, कवयः, क्रान्तिकारिणः भारते संस्कृतनिष्ठाः विशेषरूपेण आसन्। एवमेव रामनाथ प्रणय महोदयः एषोऽपि अत्यन्तं धुरीणः आसीत्। एषः सुभाष चंद्र बोस महोदयस्य सेनायाम् एषः कार्यं कृतवान् अस्ति। एवं रामनाथ महोदयः सः गीतानि लिखितवान् विशेषरूपेण, क्षम्यतां, रामनाथ महोदयः गीतानि, कविताः लिखति स्म। कीदृश कविताः इति चेत् व्यर्थं मुञ्चन लोचन नीरम् इति वदति देशभक्तानां कृते, हे देशभक्ताः, भवन्तः भवताम् अश्रूणि व्यर्थं न त्यजन्तु, अत्यन्तं शूराः भवन्तु, भवताम् अश्रूणि अन्तः स्थापयन्तु, हृदये स्थापयन्तु, भारतमातुः विमोचनार्थं, स्वातन्त्र्यार्थं नित्यं यत्नं कुर्वन्तु इति कवितासु सह जागरणं करोति। एवं हरिदत्त पालीवाल महोदयः सोऽपि सुभाष चंद्र बोस महोदयस्य सेनायाम् आसीत्। सः लिखति, पश्यन्तु, अटल क्रान्तेर्गायत गीतं प्रलयताण्डवं मण्डयत शान्तं गगनं विक्षोभ्यत द्विषतां हृदयं कंपयत इति। पश्यन्तु, क्रान्तिकारिणां श्लोकाः कीदृशाः भवन्ति इति चेत् अटल क्रान्तेर्गायत गीतं प्रलय ताण्डवं मण्डयत इति। पश्यन्तु, एतादृशं श्लोकं श्रुत्वा एव हृदये तादृश चेतना जागर्ति, राष्ट्रभक्तिः जागर्ति। अधुनैव अहं किमपि कुर्याम् इति प्रेरणा जागर्ति। एवं अनेके जनाः राष्ट्रकार्याय संस्कृतनिष्ठाः अनेके जनाः राष्ट्रकार्यं कृतवन्तः। तत्र सुभाष चंद्र महोदयस्यापि विषये सुभाषचरितम् इत्येव संस्कृत तस्य महोदयस्य आत्मकथां रचितवन्तः सन्ति संस्कृत भाषायाम्। एवमेव शिवाजी कृष्णवर्मा महोदयः, पंडिता रमाबाई महोदय, एवं अनंतराम शास्त्री महोदयः, एवं विष्णु दामोदर चिटाले महोदयः, विनोदा भावे महोदयः, साक्षात् महात्मा गांधी महोदयः, एवं लाला लजपत राय महोदयः, एवं अनेके जनाः प्रत्यक्ष रूपेण परोक्ष रूपेण च संस्कृतं पठितवन्तः। संस्कृत भाषया, संस्कृत काव्य द्वारा, संस्कृत नाटक द्वारा, संस्कृत गद्य द्वारा च अत्यन्तं प्रेरिताः आसन्। अनेके जनाः भारत भक्ताः ये सन्ति, ये क्रान्तिकारिणः भवन्तु अथवा शान्तिप्रियाः वा भवन्तु, अत्यधिक जनाः
भगवद्गीतां च अत्यन्तम् आदर्शरूपेण दृष्टवन्तः एवं संस्कृतकार्यार्थं ये आसन् ते राष्ट्रकार्यं कृतवन्तः संस्कृतकार्येण सह राष्ट्रकार्यं राष्ट्रं सर्वदा जीवेत तदर्थम् एकमेव लघु कथां वदामि यस्मिन् राष्ट्रे साहित्यं तिष्ठति यस्मिन् राष्ट्रे तस्य राष्ट्रस्य साहित्यं चिरं तिष्ठति तदा एव तद् राष्ट्रजनाः चिरं जीवन्ति इत्यस्य उदाहरणार्थं यदा फ्रांस् इत्यादि देशेषु द्वितीयमहायुद्धं यदा जातं तस्मिन् काले सर्वे जनाः जर्मन् इत्यादिषु देशे सर्वे युद्धार्थं गच्छन्ति स्म तदा सर्वे जनाः युद्धार्थं गच्छन्ति कश्चन जनः सः उपविश्य ग्रन्थालये उपविश्य लेखनकार्यं करोति स्म इति किमर्थं भो भवान् लिखति युद्धकालः सन्निहितः अस्ति भवान् युद्धार्थम् आगच्छतु इति तं पृच्छन्ति तदा सः जनः वदति यदि युद्धे पराजयः भवति तर्हि राष्ट्रं रक्षितं न भवति राष्ट्रविषये कोऽपि कथयितुं न भवति अत एव एतद् साहित्यं यदस्ति साहित्यरचनां यदि अहं करोमि तेन पुनः राष्ट्रभक्ति जागर्ति राष्ट्रं पुनः कदाचित् तिष्ठति इति मत्वा सः साहित्यरचनां करोति राष्ट्रविषये लिखति वयं सर्वेपि हिब्रू भाषायाः विषये जानीमः एव इस्रेल् देशे हिब्रू भाषिणः अत्यन्तं विरलाः एकः द्वौ अत्यन्तं डेड् लैंग्वेज आसीत् केषाञ्चन एव जनानां प्रयत्नेन समग्र राष्ट्रमेव पुनः स्थापितम् अभवत् तथैव संस्कृत भाषाया अस्ति भारतस्य आत्मा अस्ति भारतस्य गौरवमस्ति इति उक्त्वा अहम् अनेन विरमामि यतः 10:09 अभवत् मह्यं यः समयः प्रदत्तः आसीत् ततोपि अधिकमेव समयम् अहं स्वीकृतवान् वक्तव्यविषयाः अनेके सन्ति परम् अनेन अहम् अधुना विरमामि सर्वेभ्यः धन्यवादाः नमो नमः महोदयेभ्यः महोदयाः सम्यक् रूपेण चर्चितवन्तः संस्कृतज्ञानां च का भूमिका आसीत् अस्माकं स्वतन्त्रता आन्दोलने स्पष्टमस्ति महोदयेभ्यः बहुशः धन्यवादाः धन्यवाद यापनाय प्रशिक्षकं श्री दिवाकर्मणि त्रिपाठिनं महोदयम् आह्वयामि इदानीम् अतिथीनां कृते धन्यवादः अहं क्षणम् एकमेव वाक्यं वक्तुम् इच्छामि कृपया एतादृशम् अत्युत्तम एतादृशीं कक्ष्यां चालयन्तः सन्ति एते नित्यं तेषां कार्याणि बहूनि सन्ति तथापि एतादृश विशिष्टकक्ष्याः चालयन्ति संस्कृतं पाठयन्ति तदर्थम् अत्र विद्यमानछात्राः नित्यं पठन्तु अन्यान् अपि प्रेरयन्तु इति मम एकं निवेदनं धन्यवादाः पुनः एकवारं महोदयेभ्यः धन्यवादाः उत्तरप्रदेश संस्थानस्य मुख्यं लक्ष्यं संस्कृतस्य प्रचारः प्रसारः इत्यर्थमपि महोदयाः अस्मान् प्रेरितवन्तः उत्तमम् महोदयाः धन्यवादः वंदे संस्कृत मातरम महतः हर्षस्य विषयोऽयं यत् एतादृश विद्वांसः अस्मन् मध्ये समागताः सन्ति। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन आयोजितेस्मिन् प्रेरणासत्रे प्रेरकेभ्यः राष्ट्रीय संस्कृत विश्वविद्यालयस्य सहायकाचार्येभ्यः डॉक्टर
कुमार बागेवाड़ी मठ वर्येभ्यः उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दान् धन्यवादान् समर्पयामि। एते महोदयाः सम्यक् रूपेण भारतीय स्वातन्त्र्ये संस्कृतस्य योगदानमिति विषयम् अधिकृत्य संस्कृतस्य माहात्म्यं निगदितवन्तः। एते महोदयाः उक्तवन्तः यत् बंकिमचन्द्र चटर्जी महोदयस्य वन्दे मातरं गीतं यद्यपि संस्कृत बंगला मिश्रितम् आसीत् तथापि संस्कृतध्वनिभिः संपूर्ण देशभक्तेः प्रतीकम् अभवत्। संस्कृतस्य माध्यमेन स्वातंत्र संदेशाः केवलं शिक्षितवर्गेण अपितु साधुजनानां प्रवचनैः ग्राम्यजनानाम् अपि हृदयेषु प्रविष्टाः। महर्षयः आचार्याः सन्यासिनः संस्कृत श्लोक प्रवचनैः ग्राम्यजनानाम् अपि हृदयेषु संस्कृतं प्रविष्टाः। एतेषां जनानां चित्तं जागरूकं कृत्वा त्यागस्य, एकतायाः अथ च साहसस्य भावनं प्रसारयति स्म। अतः एव संस्कृतं केवलं भारतस्य प्राचीन संस्कृतेः प्रतीकं न अपितु स्वाधीनतायाः संग्रामे एकं शक्तिशाली शस्त्रम् अभवत्। तस्य प्रेरणा भारतवासी स्वराज्यं तस्य प्रेरणया भारतवासिनः स्वराज्यं प्राप्तवन्तः। एवं प्रकारेण ये अस्मान् बोधितवन्तः ते पौनः पुण्येन धन्यवादार्हाः। अतः अहं महोदयानां हार्दिकं धन्यवादं महोदयेभ्यः हार्दिकान् धन्यवादान् वितनोमि। अथ च ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजना अंतर्गतम प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण क्षेत्र योजना ये साम निदेशने शनैः स्वलक्ष्यं प्राप्यमाणा अस्ति। तादृग्भ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः श्री विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादां विनज्मि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः पर्यवेक्षकेभ्यः श्रीमद्भ्यः श्री भगवान सिंह महोदयेभ्यः हार्दं धन्यवादं वितनोमि। अथ च ऑनलाइन प्रशिक्षणं येषां नेतृत्वे सम्प्रति सम्पद्यते तादृश प्रशिक्षण प्रमुखेभ्यः श्रीमद्भ्यः सुधिष्ठ कुमार मिश्र वर्येभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने, कक्षा प्रबंधने, न्यूनाति दोष परिहरणे, प्रशिक्षक प्रबंधने च निरंतरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्रीमद्भ्यः धीरज मैठाणी दिव्यरंजन सुश्री राधा शर्म चेतेभ्यः महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। प्रेरणा सत्र संचालने सहायकेभ्यः डॉक्टर सत्यप्रकाश मिश्र, रजनीश, आस्था, पूजा, शशिकांत प्रभृतिभ्यः हार्दान् धन्यवादान् समर्पयामि। कार्यक्रमे मंगलाचरणं, गीतिकाम्, अनुभवं, प्रतिभा प्रदर्शनं मिति विविधान् कार्यक्रमान् प्रस्तुतवद्भ्यः अन्येभ्यः उपस्थितेभ्यः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यश्च हार्दिकं धन्यवादान् वितनोमि। एवं उक्त्वा स्ववाचं विरमामि। नमो नमः। बहुत्तमं। श्री दिवाकर मणि त्रिपाठी महोदयेभ्यः ये सर्वेषां कृते धन्यवादं विज्ञापितवन्तः, तेभ्यः अहं धन्यवादं विज्ञापयामि। इतः परं सूचना दानार्थं शान्ति मंत्रार्थं च अहं प्रशिक्षकं
रजनीश महोदयम् आह्वयामि। सर्वेभ्यो नमो नमः। काश्चन सूचनाः सन्ति। श्वः एकवारं पुनः वयं सर्वे मिलिष्यामः। सर्वे समूहः अत्रैव 3वादनतः 4वादनपर्यन्तं भविष्यन्ति। तत्र प्रतियोगिता द्वयं भविष्यति। एका संस्कृतगीत एवं च श्रीमद्भगवद्गीतायाः श्लोकोच्चारणं। तत्र सर्वे आमन्त्रिताः सन्ति। पुनश्च परश्वः रविवासरः अस्ति। अतः परश्वः आरभ्य भवन्तः स्वसमूहे या सूचना आगमिष्यति तदानुसारेण स्वसमूहस्य लिङ्क् माध्यमेन पठिष्यन्ति। इतोपि अस्यां कक्षायां भवन्तः पठितवन्तः। अतः सर्वेषां भवतामपि दायित्वं भवति यत् भवान् अन्यान् अपि संस्कृत पठनार्थं प्रेरयन्तु। एकैकः न्यूनातिन्यूनं 4-5 जनान् संस्कृत पठनार्थं प्रेरयन्तु। तेषां पञ्जीकरणं कारयन्तु। यथा महोदय अपि उक्तवन्तः, यथा भवन्तः जानन्ति एव यत् उत्तर प्रदेश संस्कृत संस्थान द्वारा प्रातः 8वादनतः रात्रौ 8वादनपर्यन्तं कक्षाः चलन्ति। अतः जनान् संस्कृतं प्रति प्रेरयन्तु इति निवेदनम् अस्ति। इदानीं शान्तिमन्त्रं वदामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। नमो नमः। महोदय नमो नमः। नमो नमः। सर्वे नमो नमः। इदानीं सर्वेभ्यो नमो नमः। एतत् सत्रं समाप्तं। सर्वेभ्यो नमो नमः।